नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य षष्ठाध्यायस्य प्रश्नोत्तरस्य प्रथमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। नाट्यशास्त्रं कः अरचयत्? भरतमुनिः। नाट्यशास्त्रं कीदृशं काव्यं भवति? दृश्य काव्यं। भरतमुनि रचितस्य नाट्यग्रन्थस्य नाम किं? नाट्यशास्त्रं। षष्ठाध्यायारम्भे मुनयः भरतं कति प्रश्नान् अपृच्छन्? पंच प्रश्नान्। तपोधनाः के ऋषयः? पंच प्रश्नानाम् उत्तरं मुनीनां कृते कः अददात्? भरतमुनिः। संग्रहः कः? सूत्रभाष्ययोः विस्तरेण दत्तार्थः यदि समासेन निबध्यते सः संग्रह उच्यते। यथा विस्तरेण परिष्टानामर्थानां सूत्रभाष्ययोः निबंधो यः समासेन स संग्रह। विदुर्बुधाः अपि च उच्यते यत् रस भाव अभिनय धर्म वृत्ति प्रवृत्ति सिद्धि स्वर वाद्य गान रंगमंचान् एतान् सर्वान् संग्रह इति वदन्ति। यथा रसाः भावा ह्यभिनयाः धर्मवृत्ति प्रवृत्तयः सिद्धि स्वरास्तथा तोद्यम गानम रंगम च संग्रह। कारिका का सूत्रस्यार्थः यदि अल्पाभिधा वृत्त्या इत्युक्ते अभिधानेन संक्षेपेण प्रकाश्यते सा एव नाट्यपंडितैः कारिका इति उच्यते। यथा अल्पाभिधानेनार्थो यः समासेनोच्यते बुधैः सूत्रतः सा तु विज्ञेया कारिकाश्चार्थदर्शिनी। निरुक्तं किं? यत्र नाना प्रकारकानां आश्रय शब्देभ्यः ये शब्दाः उत्पद्यन्ते व्याकरण अन्वय द्वारा धातूनां अर्थानां कारणात् ते प्रसारिताः संकुचितादयः यत्र जायन्ते तथा च यत्र समासेन संक्षिप्तेन अर्थः उच्यते तादृशं संक्षिप्तार्थसूचकं धातुम् अर्थं वचनं निरुक्तम् इति उच्यते। यथा स्थापितोऽर्थो भवेद्यत्र समासेनार्थसूचकाः धात्वर्थवचनेनेह निरुक्तं तत् प्रचक्ष्यते। नाट्यशास्त्रे ब्रह्मा कति रसान् वर्णयामास? अष्टौ रसान्। नाट्यशास्त्रे अष्टौ रसाः के भवन्ति? शृंगार हास्य करुण रौद्र वीर भयानक विभत्स अद्भुत इति। यथा शृंगार हास्य करुणाः रौद्र वीर भयानकाः विभत्साद्भुत संज्ञो चत्यष्टौ नाट्ये रसाः स्मृताः। द्रुहीणाः कः? ब्रह्मा कति भावाः सन्ति? त्रयः। रसाणां कति भावाः सन्ति? त्रयः। त्रयः भावाः के? स्थायी भावः संचारी भावः सात्विक भावाः इति। कति स्थायी भावाः सन्ति? अष्टौ। अष्टौ स्थायी भावाः के? रति हास शोक क्रोध उत्साह भय युगुप्सा विस्मयाः।
इति यथा रतिर्हासश्च शोकश्च क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयश्चेति स्थायी भावाः प्रकीर्तिताः कति संचारी भावाः सन्ति त्रयस्त्रिंशत् कति व्यभिचारी भावाः सन्ति त्रयस्त्रिंशत् संचारी भावस्य अन्य नाम किं व्यभिचारी भावः त्रयस्त्रिंशत् संचारी भावाः के भवन्ति निर्वेद ग्लानि शंका असूया मद श्रम आलस्य दैन्य चिंता मोह स्मृति धृति व्रीड़ा चपलता हर्ष आवेग जड़ता विषाद औत्सुक्य निद्रा अपस्मार सुप्त प्रबोध अमर्ष अवहित्थ उग्रता मति व्याधि उन्माद मरण त्रास वितर्कादयः इति यथा निर्वेदग्लानि संकाख्या तथा सूया मदश्रमाः आलस्यं चैव दैन्यं च चिन्ता मोहः स्मृतिर्धृतिः व्रीड़ा चपलता हर्ष आवेगो जड़ता तथा गर्भो विषाद औत्सुक्यं निद्रापस्मार एव च सुप्तं प्रबोधमर्षस्वाप्यवहित्थ मथोग्रता मतिर्व्याधिस्तथोन्माद तथा मरणमेव च त्रासश्चैव वितर्कश्च विज्ञेयाः व्यभिचारिणाः त्रयोस्त्रिंशद्दमी भावाः समाख्यातास्तु नामताः अद्य एतावत् पर्यन्तं प्रथम भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः द्वितीय भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।